श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे अष्टोत्तरशततमः सर्गः। रावणेन दुर्निमित्तदर्शनम्। सरथं सारथिर्हृष्टः परसैन्यप्रदर्शनम्। गन्धर्वनगराकारं समुच्छ्रितपताकिनम्। युक्तं परमसम्पन्नैः वाजिभिः हेममालिभिः युद्धोपकरणैः पूर्णं पताकाध्वजमालिनम्। ग्रसन्तमिव चाकाशं नादयन्तं वसुन्धरां प्रणाशं परसैन्यानां स्वसैन्यानां प्रहर्षणम्। रावणस्य रथं क्षिप्रं चोदयामास सारथिः तमापतन्तं सहसा स्वनवन्तं महास्वनं। रथं राक्षसराजस्य नरराजो ददर्शः। कृष्णवाजिसमायुक्तं युक्तं रौद्रेण वर्चसा तटित्पताकागहनं दर्शितेन्द्रायुधायुधम्। शरधारा विमुञ्चन्तं धारासारमिवाम्बुदं तं दृष्ट्वा मेघसङ्काशम् आपतन्तं रथं रिपोः। गिरेर्वज्राभिमृष्टस्य दीर्यतः सदृशस्वनं विस्फारयन् वै वेगेन बालचन्द्रनतं धनुः। उवाच मातलिं रामः सहस्राक्षस्य सारथिं मातले पश्य संरब्धम् आपतन्तं रथं रिपोः। यथापसव्यं पतता वेगेन महता पुनः समरे हन्तुमात्मानं तथा तेन कृता मतिः। तदप्रमादम् आतिष्ठन् प्रत्युद्गच्छ रथं रिपोः। विध्वंसयितुमिच्छामि वायुर्मेघमिवोत्थितम्। अविक्लबम् असम्भ्रान्तम् अव्यग्रहृदयेक्षणम् रश्मिसञ्चारनियतं प्रचोदय रथं द्रुतम्। कामं न त्वं समाधेयः पुरन्दररथोचितः युयुत्सुरहमेकाग्रः स्मारये त्वां न शिक्षये। परितुष्टः स रामस्य तेन वाक्येन मातलिः प्रचोदयामास रथं सुरसारथिसत्तमः। अपसव्यं ततः कुर्वन् रावणस्य महारथं चक्रोत्क्षिप्तेन रजसा रावणं व्यवधानयत्। ततः क्रुद्धो दशग्रीवः ताम्रविस्फारिते क्षणः रथप्रतिमुखं रामं सायकैरवधूनयत्। धर्षणामर्षितो रामः धैर्यं रोषेण लम्भयन् जग्राह सुमहावेगम् ऐन्द्रं युधिशरासनम्। शरांश्च सुमहातेजाः सूर्यरश्मिसमप्रभान् तदोपोढं महद्युद्धम् अन्योन्यवधकाङ्क्षिणोः। परस्पराभिमुखयोः द्रुप्तयोरिव सिंहयोः।
ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः समेयुर्द्वैरथं द्रष्टुं रावणक्षयकाङ्क्षिणः समुत्पेतुरथोत्पाताः दारुणारोमहर्षणाः रावणस्य विनाशाय राघवस्य जयाय च प्रवर्षरुधिरं देवः रावणस्य रथोपरि वातामण्डलिनस्तीक्ष्णाः ह्यपसव्यं प्रचक्रमुः महद्गृध्रकुलं चास्य भ्रममाणं नभस्थले येन येन रथो याति तेन तेन प्रधावति सन्ध्यया चावृता लङ्का जपा पुष्पनिकाशया दृश्यते सम्प्रदीप्तेव दिवसेऽपि वसुन्धरा स निर्घाता महोल्काश्च सम्प्रचेरुर्महास्वनाः विषादयंस्ते रक्षांसि रावणस्य तदाहिताः रावणश्च यतस्तत्र सञ्चचालवसुन्धरा रक्षसाञ्च प्रहरतां गृहीता इव बाहवः ताम्राः पीताः सिताः श्वेताः पतिताः सूर्यरश्मयः दृश्यन्ते रावणस्याङ्गे पर्वतस्येव धातवः गृध्रैरनुगताश्चास्य वमन्त्योज्ज्वलनं मुखैः प्रणेदुर्मुखमीक्षन्त्यः संरब्धम् अशिवं शिवाः प्रतिकूलं ववौ वायुः रणे पांसून् समाकिरन् तस्य राक्षसराजस्य कुर्वन् दृष्टिविलोपनम् निपेतुरिन्द्राशनयः सैन्ये चास्य समन्ततः दुर्विषह्यस्वना घोराः विना जलधरस्वनम् दिशश्च प्रदिशः सर्वाः बभूवुस्तिमिरावृताः पांशुवर्षेण महता दुर्दर्शञ्च नभोऽभवत् कुर्वन्त्यः कलहं घोरं शारिकास्तद्रथं प्रति निपेतुः शतशः तत्र दारुणं दारुणारुताः जघनेभ्यः स्फुलिङ्गांश्च नेत्रेभ्योऽश्रूणि सन्ततं मुमुचुः तस्य तुरगाः तुल्यम् अग्निं च वारि च एवं प्रकारा बहवः समुत्पाता भयावहाः रावणस्य विनाशाय दारुणाः सम्प्रजग्निरे रामस्यापि निमित्तानि सौम्यानि च शुभानि च बभूवुर्जयशंसीनि प्रादुर्भूतानि सर्वशः निमित्तानि च सौम्यानि राघवः स्वजयाय च दृष्ट्वा परमसंहृष्टः हतं मेने च रावणम् ततो निरीक्ष्यात्मगतानि राघवः रणे निमित्तानि निमित्तकोविदः जगामहर्षं च पराञ्च निर्वृतिं चकारयुद्धे ह्यधिकं च विक्रमम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 800तमः सर्गः।